ಶ್ರೀ ಗಣಪತಿ ಶಾರದಾ ಗುರುಭ್ಯೋ ನಮಃ ಶ್ರೋತೃಗಳಿಗೆ ಅವಧೂತ ಗೀತೆಯ ಏಳನೇ ಅಧ್ಯಾಯದ ಶ್ಲೋಕ ಗಾಯನಕ್ಕೆ ಸ್ವಾಗತ ಕರ್ಪಟ ವಿರಚಿತ ಪಂಥ್ಯ ಪುಣ್ಯ ವಿವರ್ಜಿತ ಪಂಥ ಶೂನ್ಯಾರಿ शुद्धनिरोजनसमरसमग्नः लक्ष्यालक्ष्यविवर्जितलक्ष्यो युक्तायुक्तविवर्जितदक्षः केवलतत्त्वनिरोजनपूतो वादविवादः कथमवधूतः आशापाशविबन्धविमुक्तः शौचाचारविवर्जितयुक्तः एवं सर्वविवर्जितसतः तत्त्वं शुद्धनिरञ्जनमतः कथमिह देहविदेहविचारः कथमिह रागविरागविचारः निर्मलनिश्चलगनाकारम् स्वयमिह तत्त्वं सहजाकारम् कथमिह तत्त्वं विन्दति यत्र रूपमरूपं कथमिह तत्र गगनाकारः परमो यत्र विषयीकरणं कथमिह तत्र गगनाकार निरह तत्वनहंस कथमिह भिन्न विभिन्न बंध विबंध विकार विभिन्न केवल तत् वा निरंतर सर्वम योग वियोगो कथनिह गर्वम एवम परमनिरुतर सर्वम एवम कथनिह सार विसारम केवल तत्व निरंजन सर्वम गगन आकार निरातर शुद्धम एवम संग विसंगम स किं कथमिह रङ्गविरङ्गम् योगवियोगो रहितो योगी भोगवि भोगो रहितो भोगी एवं चरति हि मन्दं मन्दं मनस कल्पितसहनन्दम् बोधवि बोधो सततं युक्तो द्वैता द्वैते कथमिह मुक्तः सहजो विरजः कथमिह योगी शुद्धनिरोजन समरस सा भोगी भग्ना भग्नविवर्जित भग्नो लग्ना लग्न विवर्जित लग्नः एवं कथमिह सारविसारः समरस तत्त्वम् ददनाकारः सततं सर्वविवर्जितयुक्तः सर्वतत्त्वविवर्जितमुक्तः एवं कथमिह जीवितमरणम् ध्यानाध्यानैः कथमिह करणम् इन्द्रजालमिदं सर्वं यथा मरुमरीचिका अखण्डितमनाकार वर्तते शिवः धर्मादौ मोक्षपर्यन्तं निरीह सर्वथा वयं कथं रागविरागैश्च कल्पयन्ति विपश्चितः విందతి విందతి నహి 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 వింద్రోక్ష నమస్తే శారదే దేవి కాశ్మీరపురవాసిని మహం ప్రాథయే నిత్యం విద్యాదానం చేహి మే నమస్కార